ताने ताने द्वैधाचि करणम् अस्मिन् अधिकरणे अवघातस्य दृष्टार्थत्व उपपाद्यते व्रीहि अवहन्ति इति विषयवाक्यम् तत्र अवघातस्य त्वभावनायां कर्णत्वेनान्वयः इति पूर्वदेव भावार्थाधिकरणे धात्वर्थस्य फलभावनायां कर्णत्वेनान्वयः इति निरूपितम्। प्रतिपदाधिकरणे वाक्ये एक एव पदार्थः कर्णत्वेन भावनायां वेति इति निरूपितम्। कोऽसौ पदार्थः इति पृष्टे भावार्थाधिकरणे एव फलभावनायां कर्णत्वेन अन्वेति इति निरूपितम्। व्रीहि अवहन्ति इत्यत्र अवघातः धात्वर्थः तस्य फलभावनायां कर्णत्वेन अन्वयः एवं तण्डुलान् विनष्टि इति वाक्यमस्ति। तत्रापि धात्वर्थस्य पेषणस्य फलभावनायां कर्णत्वेन अन्वयः अयं क्रमः व्रीहीन् अवहन्ति तण्डुलान् विनष्टि प्रौढाशं श्रपयति इति। अत्र प्रश्नः फलभावनायाम् अवघातः कारणत्वेन अन्वयति। तत्र फलम् किम्? व्रीहयः फलम् इति वक्तव्यम्, यतः द्वितीयान्तप्रयोगः वर्तते। व्रीहीम् अवहन्ति इति ओदनम् पचति इत्यत्र, यथा पाकस्य ओदनः फलम् तथा व्रीहीम् अवहन्ति इत्यत्र अवघातस्य फलम् व्रीहयः इति वक्तुम् न शक्यते। कुतः? व्रीहीणाम् अवघातजन्यत्वम् नास्ति, न हि व्रीहयः अवघातेन जन्यन्ते। वैतुष्यम् फलमिति चेत् तदपि नास्ति। वैतुष्यम् नाम तुषविमोकः। अयम् तुषविमोकः अवघातेन जन्यते इति लोकसिद्धम् इति तस्य विधानम् नापेक्षितम्। अतः अवघातः वैतुष्यार्थम् विधीयते इति वक्तुम् न शक्यते। पुनः शङ्कते, नियमः फलम् इति कोऽसौ नियमः अवघातः वैतुष्यार्थम् विधीयते इति मास्तु। वैतुष्यजनकत्वम् अवघातस्य
अर्थतः प्राप्तम् लोकतः प्राप्तम् इति पूर्वोक्तम्। इदानीं शङ्कते नियमो विधीयते न अवघातः विधीयते नियमः विधीयते। नियमो नाम वैदुष्यम् हि यथा अवघातेन भवति अश्वकुट्टनादेः अपि भवति। अवघातात् अश्वकुट्टनादेश्च वैदुष्यम् भवति इति पक्षे विदरणादिकमपि अर्थप्राप्तम् वर्तते इति तद्व्यावृत्तिफलकः नियमः विधीयते इति। एवञ्च व्रीहेण भवन्ति इत्यत्र नियमो विधीयते फलम् तावत् पक्षे विदलनादिकमपि प्रयोजनानुसारेण यदा प्राप्तम् भवति तद्व्यावृत्तिः। एवञ्च व्रीहेण वहन्ति इत्यत्र अप्राप्तांश पूरणात्मकः नियमः विधीयते तेन तावत् इतरस्य उपायस्य व्यावृत्तिः लभ्यते। उपायान्तरव्यावृत्तिः फलम् उपायान्तरव्यावृत्तिफलकः अप्राप्तांशपूर्णात्मकः नियमः विधीयते इति। तत्र वदति तस्यापि वैफल्यात् इति। अस्य नियमस्य विधानेन किम् प्रयोजनम् इति तदति। नियमस्य विधानेन अदृष्टम् भवति इति वक्तव्यम्। तत्र वदति पूर्वपक्षी अदृष्टम् अवश्य कल्पनीयम् चेत् अवघातादेव अदृष्टम् भवति इति उच्यताम्। व्रीहीम् अवहन्ति इत्यस्ति। अवघातस्तु शब्दार्थः शब्दार्थात् अवघातात् अदृष्टम् भवति इति कल्पनापेक्षया अशब्दार्थात् नियमात् अदृष्टम् भवति इति किमर्थम् वक्तव्यम्। नियमापूर्वम् इत्यस्य अर्थः नियमजन्यम् अपूर्वम् इति। अशब्दार्थस्य नियमस्य फलम् अपूर्वम् इति किमर्थम् कर्तव्यम्। अतः अवघातः शब्दः अपूर्वार्थम् विधीयते। इदञ्च अपूर्वम् किम् निष्ठम् व्रीहिनिष्ठम् न। अपूर्वत्वावच्छिन्नम् प्रति आत्मा समवायिकारणम् भवति। अपूर्वत्वावच्छिन्नम् प्रति आत्मत्वावच्छिन्नम् समवायिकारणम् नाम समवायसम्बन्धेन अपूर्वत्वावच्छिन्नम् प्रति तादात्म्यसम्बन्धेन आत्मा कारणम् इति कार्यकारणभावः। एवञ्च आत्मभिन्ने अपूर्वम् न भवति इति कृत्वा इदमपूर्वम् व्रीहिनिष्ठम् इति न वक्तव्यम्। तर्हि व्रीहीन् इत्यस्य कथमन्वयः इति चेत् तत्र
अपूर्वार्थम विधीयते व्रीहयस्तु अवघाताः भवन्ति इति वक्तव्यम् तथा च व्रीहि विशिष्टाः तथा च व्रीहि विशिष्टाः अवघाताः अदृष्टार्थम् आराधकारकत्वेन विधीयते इति अत्र पूर्ववदेव इति पंक्तिरस्ति अतः पूर्ववदेव व्रीह एव अवघातार्था इति पंक्तिः वर्तते पूर्ववदेव इत्यस्य अर्थः यथा धात्वर्थस्य करणत्वेन अन्वये सति सोमादेः धात्वर्थे विशेषणत्वम् तद्वत् व्रीहीणामपि धात्वर्थे विशेषणत्वम् इति एवञ्च व्रीहिविशिष्ट अवघातः अदृष्टार्थम् विधीयते इति अवघातः आरादुपकारकः भवति तत्र उपकारकम् द्विविधम् सन्निपत्योपकारकम् आरादुपकारकम् इति अत्र अवघातस्य आराधुपकारकत्वम् पूर्वपक्षिणा उच्यते पूर्वपक्षी एवम् मन्यते अदृष्टार्थत्वे आराधुपकारकम् दृष्टार्थत्वे सन्निपत्योपकारकम् इति तत्र संगतिः एवं भवति पूर्वं चोदनापुरारम्भः इत्यधिकरणे अदृष्टम् आत्मनिष्ठमेव इत्युक्तम् आत्मनिष्ठम् अदृष्टम् अवान्तरव्यापारः सन्निहितत्वात् इत्युक्तम् तत्र स च फलबलात् आत्मनिष्ठः अपूर्वम् तदवान्तरव्यापारः स च फलबलात् आत्मनिष्ठः इति पूर्वाधिकरणे उक्तम् तत्सिद्धान्तम् आश्रित्य अत्र शङ्कते अपूर्वम् आत्मनिष्ठमेव इति एवञ्च पूर्वाधिकरणसिद्धान्तम् आश्रित्य अत्र पूर्वपक्षः क्रियते इति सङ्गतिः अत्र सिद्धान्तः दृष्टसम्भवे अदृष्टम् न कल्पनीयम् दृष्टे सम्भवति अदृष्टकल्पनस्य अन्यायीयत्वात् इति न्यायः अतः दृष्टः विदुषीभावः एव फलम् अवघातस्य एवञ्च दृष्टम् विदुषीभावम् उद्दिश्य अवघातः विधीयते तत्र प्रश्नः विदुषीभावम् प्रति अवघातस्य करणत्वम् आक्षेपादेव प्राप्तमस्ति इति विधिः व्यर्थः इति तत्र उच्यते दडनादि उपायान्तरव्यावृत्तिफलक नियमस्यैव अवघाताश्रितस्य अदृष्टार्थम् विधेयत्वात् इति
विदरणादि उपायांतर व्यावृत्ति फलकः यः नियमः सः अवघात निष्ठः सः अदृष्टार्थं विधीयते इति। विधेः विषयः भवति अवघातः, अवघातस्य फलं पितृषी भावः इति प्रथमतः उक्तम्। तर्हि अयं कार्यकारणभावः लोकतः सिद्धं किल इति चेत् नियमः एव अस्माभिः विधीयते। नियमस्तु अवघाताश्रितः, अवघाताश्रितः नियमः अदृष्टार्थं विधीयते। दलनादि अन्यः उपायः, तस्य उपायान्तरस्य व्यावृत्त्यर्थं नियमः विधीयते। अयं नियमः अवघातनिष्ठः नाम, यदि अयं पुरुषः दलनादिकम् आश्रयते तदानीम् अवघातः एव स्वीकार्यः इति नियमः। एवञ्च अवघाते अयं नियमः वर्तते, अप्राप्तांशपूर्णम् नियमः। यदि उपायान्तरस्य प्राप्तौ अवघातस्य अप्राप्तिः भवति, उपायान्तरप्राप्तौ अवघातस्य अप्राप्तिर्भवति, तादृश अप्राप्तिफलकत्वम् अत्र उच्यते। दलनादि उपायान्तरव्यावृत्तिफलकः नियमः अयम्। अस्य नियमस्य किं प्रयोजनमिति चेत् अपूर्वं प्रयोजनम् इति। अत एव कृष्णलचनौ अवघाताभावेन तस्य लोपः, प्राजापत्यं घृते चरं निर्वपेत् इत्यस्ति। तत्र कृष्णलं चरं निर्वपेत् इति श्रुतिः। कृष्णलः नाम सुवर्णखण्डः, तत्त्वचिन्तामणिव्याख्याने सुवर्णमाषः इति लिखितम्। सुवर्णखण्डः कृष्णलः, कृष्णलं चरुं निर्वपे इत्यस्ति। तत्र अवघातः नास्ति, तत्र अवघातः कथं भवितुमर्हति? अवघातस्तावत् वितुषीभावार्थं भवति। कृष्णलचरौ तावत् अवघातः नास्ति, एवञ्च अवघातस्तावत् वितुषीभावार्थः। वितुषीभावार्थः यः अवघातः तत्र नियमः भवति, तस्य नियमस्य अदृष्टं फलम्। अदृष्टं फलम् कृष्णलचरौ वितुषीभावः नास्ति। व्रीहिषु किल वितुषीभावः भवति, कृष्णलचरौ वितुषीभावः नास्ति। वितुषीभावार्थम् अवघातः तत्र नास्ति इति कृत्वा वितुषीभावार्थ अवघाताश्रितः नियमः अदृष्टार्थो भवतीति तत्र
अवघात रूप आश्रय नास्ती कृत्वा अवघात रूप आश्रय नास्ती कृत्वा तत्र नियमोपि नास्ति। अतएव कृष्णलचरो अवघात अभावेन तस्य नियमस्य लोपः विदुषी भावार्थं यः अवघातः तदाश्रितः नियमः। कृष्णलचरौ तावत् कृष्णले सुवर्णखण्डे विदुषी भावः न भवति इति विदुषी भावः फलकः अवघातो नास्ति अवघातनिष्ठः नियमोऽपि नास्ति इति स्थितिः। वस्तुतः नियमः विधीयते इत्यपि नास्ति। व्रीहीन वहन्ति इत्यत्र नियमो न विधीयते अवघात एव विधीयते यतः अवघातश्रौतः श्रुतिसिद्धः। व्रीहीन अवहन्ति इति श्रुतिः श्रुतिसिद्धः अवघातः एव विधीयते। अयम् अवघातः आक्षेपतः पूर्वप्रवृत्तो भवति। आक्षेपात् अवघातः यदा प्रवर्तते ततः पूर्वमेव अवघातः प्रवर्तते। अवघातः प्रवर्तते एवञ्च आक्षेपतः पूर्वप्रवृत्त्या विदुषी भावः फलम् एवञ्च अवघातः विदुषी भावार्थं विधीयते। शास्त्रम् अर्थापत्तितः पूर्वमेव प्रवर्तते लोकात् पूर्वमेव शास्त्रं प्रवर्तते। यदि शास्त्रं प्रवर्तते तर्हि आक्षेपः प्रतिबद्धो भवति। आक्षेपः प्रतिबद्धो भवति आक्षेपतः पूर्वमेव शब्दः विदुषीभावार्थम् अवघातं विधत्ते इति स्थितिः। तत्रोच्यते नियमः फलम् इति। अत्र प्रश्नः विदुषीभावफलं वा नियमफलं वा इति चेत् तत्र अवघातस्य फलद्वयम् एकं फलं विदुषीभावः अपरं फलं नियमः इति। तत्र प्रश्नः वैदुष्यम् अन्येनापि उपायेन जायते किल किमर्थं वैदुष्यार्थम् इदं विधातव्यम् इति शङ्का। तत्र वदति तत्र अवघातात् यथा वैदुष्यं जायते अवघातात् यथा वैदुष्यं जायते तथा अवघातात् व्रीहिषु अदृष्टमपि जायते। अयम् आशयः पूर्वं किमुक्तम् अवघातात् वैदुष्यं जायते इति कृत्वा
तत् लोकसिद्धम् इति कृत्वा अवघातः न विधीयते वैतुष्यार्थम्, अपि तु नियमः अदृष्टार्थम् विधीयते इत्युक्तम्। इदम् प्राचीनमतम्। इदानीम् किम् उच्यते, अवघात एव विधीयते, वैतुष्यार्थम् विधीयते। अयम् अवघातः नियमफलकोऽपि भवति, नियमफलकोऽपि भवति। नियमादृष्टम् इत्यस्य कोऽर्थः इति चेत्, अवघातेन यथा वैतुष्यम् जायते तथा तथा अदृष्टमपि जायते। नियमेन अदृष्टम् जायते इति नार्थः, अवघातेनैव अदृष्टम् जायते इति स्वीक्रियते। एवञ्च वैतुष्यम् अन्यप्रकारेणापि जायते किल, किमर्थम् अवघातस्य विधानम् इति शङ्कायाम् अवघातेन व्रीहिषु अदृष्टम् जायते, इदम् अदृष्टम् उपायान्तरेण न जायते इति कल्प्यते। एवञ्च अवघातस्य फलम् वैतुष्यमेव, वैतुष्यार्थमेव अवघातः विधीयते। अवघातस्य आनुषङ्गिकम् फलम् वर्तते अदृष्टम् इति। तर्हि नियमापूर्वम् इति शब्दस्य कोऽर्थः इति चेत्, नियमापूर्वम् इति शब्दस्य अर्थः कः इति चेत्, नियमजन्यम् अपूर्वम् इति न, अवघातजन्य अपूर्वमेव तत्। नियमफलकम् अपूर्वम् इत्यर्थः। अत्र व्रीहिनिष्ठम् अपूर्वम् भवति, तद् अपूर्वम् वस्तुतः जन्यमेव, न तु प्रयोजनम्। अयम् आशयः व्रीहीन् अवहन्ति इत्यस्ति। अयम् पुरुषः अवघातम् अनुतिष्ठति। इदम् अवघात अनुष्ठानम् किम् प्रयुक्तम् इति चेत्, अदृष्टप्रयुक्तम् न वैतुष्यप्रयुक्तम् इति उच्यते। अवघातेन द्वयम् जन्यते, वैतुष्यम् अपूर्वम् च, परन्तु वैतुष्यार्थमेव अयम् करोति, अपूर्वार्थम् न करोति इति अर्थसिद्धान्तः नवीनानाम्। तद् अदृष्टस्य च जन्यत्वमात्रम् लाघवात् कल्प्यते, न तु प्रयोजकत्वमपि कल्प्यते। दृष्टरूपे वैतुष्ये एव तत्कल्पनात् प्रयोजकत्वकल्पनात्। कृष्णलचरौ वैतुष्य अभावे तल्लोपः अवघातलोपः। कृष्णलचरौ वैतुष्यरूपप्रयोजकम् नास्ति, अतः तत्र अवघातः प्रयोज्योऽपि नास्ति। आर्थिकविध्यन्तरकल्पनाच्च न अनेक उद्देश्यतः, आर्थिकम् विध्यन्तरम् कल्प्यते इति
अनेक उद्देश्यकत्वं नास्ति अयम् आशयः। आहन्यात् इति विधिः, किमर्थम् आहन्यात्? विदुषी भावार्थम् आहन्यात् इति व्रीहि आवहन्ति इति वाक्यार्थः भवता उच्यते। अवघातनिष्ठः यः नियमः, सोऽपि भवता स्वीक्रियते। पश्यतु, नियमफलम् इति भवता उच्यते। अवघातस्य फलम् वैदुष्यम्, वैदुष्यार्थम् अवहन्यादिति वाक्यार्थः भवता उच्यते। तर्हि नियमार्थम् अवहन्यादित्यपि भवता उच्यते। तदर्थम् अपूर्वमपि स्वीक्रियते। अवघाते अपूर्वद्वारा नियमफलम् स्वीक्रियते, अवघाते दुष्टम् फलम् स्वीक्रियते वैदुष्यम्। यदि फलद्वयम् स्वीक्रियते तर्हि अनेक उद्देश्यकत्वम् भवति, अनेक उद्देश्यकत्वे वाक्यभेदः भवति। एकस्मिन् वाक्ये अनेकोद्देशेन एकस्य विधानम् यदि स्वीक्रियते तर्हि वाक्यभेदः दोषः। अयम् वाक्यभेदः कथम् वार्यते इति प्रश्नः। तत्र उच्यते व्रीहिन् अवहन्ति इत्यत्र व्रीहिशब्दस्य विदुषीभावविशिष्टव्रीहयः एव अर्थः। विदुषीभावविशिष्टव्रीहीम् उद्दिश्य अवधातो विधीयते इति शब्दम् आर्थिकम् विध्यन्तरम् कल्प्यते। अवघातेन नियमादृष्टम् कुर्यात् इति आर्थिकम् विध्यन्तरम् कल्प्यते। नियमादृष्टम् यद्यपि जन्यम्, परन्तु तदर्थम् विधानम् नास्ति। अवघातेन नियमादृष्टम् कुर्यात् इति विध्यन्तरम् कल्पितम् वर्तते। एकस्मिन् वाक्ये उद्देश्यद्वयम् अस्ति चेदेव वाक्यभेदः भवति। तत्र प्रश्नः पूर्वपक्षिणा कृतः, अदृष्टम् आत्मसमवेतम् किल भवति, व्रीहिनिष्ठम् कथम् भवति इति चेत्, तत्र व्रीहेन अवहन्ति, तण्डुलान् विनष्टि इत्यादौ व्रीहितण्डुलादौ अदृष्टम् अस्ति इति स्वीक्रियते। इदम् अदृष्टम् व्रीहीन् तण्डुलान् इति द्वितीयविभक्त्या व्रीहितण्डुलादि निष्ठत्वेन अवगम्यते। धर्मग्राहकप्रमाणेन अस्य अदृष्टस्य आत्मभिन्ननिष्ठत्वमपि अवगम्यते इति। कोऽर्थः इति चेत्, येन प्रमाणेन इदम् अपूर्वम् अवगम्यते
व्रीहीन अवहंती तंडुनान पिनष्टि इत्यादि प्रमाणेन तेनैव प्रमाणेन इदं अपूर्वं व्रीहि तंडुलादि निष्ठम इत्यव्यवगम्यते। एवञ्च अपूर्वं प्रति आत्मत्वेन समवायकारणत्वम् इति वक्तव्यम्। अपूर्वं प्रति आत्मत्वावच्छिन्नं समवायकारणम् इति वक्तव्यम्। किन्तु तत्त्वेन समवायकारणत्वं वक्तव्यम्, नाम अपूर्वं प्रति तत् तत् समवायकारणम् इति तत्त्वेन नाम धर्मग्राहक प्रमाण सिद्धत्वेन समवायकारणत्वं वक्तव्यम्। येन प्रमाणेन अपूर्वं सिद्ध्यति तेन प्रमाणेन सिद्धं समवायकारणम् इति वक्तव्यम्। आत्मैव समवायकारणम् इति न निर्बन्धः, व्रीहयः अपि समवायकारणम् इति। अस्यैव घटनं नैयायिकैः क्रियते, संस्कारः पुंस एव वेष्टः प्रोक्षणा भक्षणादिभिः इति। संस्कारः पुंस एव आत्म एव इति नैयायिकाः वदन्ति। एते वदन्ति संस्कारः भाव इति उभयं प्रति विधीयते इति कृत्वा अपूर्वसाधनीभूतव्रीह्युद्देशेन विधीयते इति संस्कारकर्म भवति अवघातः। अवघातस्य संस्कारकर्मत्वं स्वीकर्तव्यम्। तत्र पूर्वपक्षिणा उक्तम् अदृष्टार्थं कर्म आराधवकारकम् इति, सिद्धान्तिना उच्यते अदृष्टार्थं कर्म सर्वमपि आराधवकारकम् नास्ति। तत्र इदं संस्कारकर्म भवति अयं निर्णयः। अदृष्टविशिष्टव्रीह्युद्देशेन अवघातः विधीयते। अदृष्टम् अवघातजन्यम्, तर्हि नियमादृष्टम् इति शब्दः प्रयुज्यते किल कोऽर्थः इति चेत् नियमवैयर्थ्य अनूपत्य इदम् अदृष्टम् कल्पितमिति कृत्वा अस्य नियमादृष्टम् इति नाम, न नियमजन्यत्वात् नियमादृष्टमिति नाम इति। अत्र सिद्धान्तः क्रियते, इदं तु अपूर्वप्रमेयम्। प्राचीनैः नियमजन्यम् अदृष्टम् नियमादृष्टम् इत्युच्यते, नवीनैः नियमवैयर्थ्य अनुपपत्तिप्रसूतत्वात् नियमादृष्टमिति नाम। इदम् अदृष्टम् अवघातजन्यमेव, इदम् अदृष्टम् व्रीहिनिष्ठमेव। नियमवैयर्थ्य अनुपपत्तिप्रसूतत्वात् अस्य नियमादृष्टमिति परिभाषा। तत्र स्वतन्त्र आत्मनिष्ठ अदृष्टजनकानि यानि भवन्ति तानि प्रधानकर्माणि भवन्ति। अत्र संस्कारकर्मत्वम् अवघातस्य उक्तम्। संस्कारकर्म नाम व्रीहि संस्कारकर्मेत्यर्थः। तावता अस्य अदृष्टार्थत्वात् आराधनकारकत्वमिति न मन्तव्यम्। संस्कारकर्म यथा देवता
संस्कारकं कर्म भवति, मंत्रः देवता संस्कारकः भवति, मंत्रेण देवतायाः स्मरणं भवति, मंत्रः संस्कारकर्म भवति, परन्तु संस्कारकर्मत्वमात्रेण आराधनकारकत्वमिति नास्ति इति सिद्धान्ते विशेषः। किञ्च दृष्टोपकारकत्वम् सन्निपत्योपकारकत्वम् अदृष्टोपकारकत्वम् आराधनकारकत्वमिति नियमोऽपि नास्ति। व्रीहीन् प्रोक्षति इत्यस्ति, प्रोक्षणम् तावत् अदृष्टोपकारकम् तथापि सन्निपत्योपकारकम् भवति इत्यपि अत्र द्रष्टव्यम् वर्तते। अस्मिन् अधिकरणे प्रयोजनम् किम् भवति इति चेत्, पूर्वपक्षे व्रीहीन् अवहन्ति इत्यत्र व्रीहिविशिष्ट अवघातः अदृष्टार्थम् विधीयते इति स्वीकृतम्। तर्हि अवघातार्थः व्रीहिः इति लब्धम्। व्रीहिव्रियजेत इति यागार्थव्रीहयः सन्ति, तेन किम् लभ्यते इति चेत्, पूर्वपक्षे अवघातार्थव्रीहयः अन्ये व्रीहिभिर्यजेत इति यागार्थ इति उक्ताः, यागार्थव्रीहयः अन्ये इति लभ्यते। यागार्थव्रीह्यपेक्षया व्रीह्यन्तरम् अवघातार्थम् उपादेयम् पूर्वपक्षे, सिद्धान्ते तथा नास्ति। सिद्धान्ते तावत् व्रीहयः अवघातेन संस्क्रियन्ते इति स्वीक्रियते। संस्कारो नाम कार्यान्तरयोग्यताकरणम्। तर्हि संस्कृताः व्रीहयः उत्तरत्र प्रयोक्तव्याः। संस्कृताः व्रीहयः उत्तरत्र उपयोक्तव्याः। तर्हि यागे एते संस्कृताः व्रीहयः उपयोक्ष्यन्ते इति विशेषः। पूर्वपक्षे व्रीहिभेदः, सिद्धान्ते तु व्रीह्यैक्यम् इति प्रयोजनभेदः।